सर्वेभ्यो नमो नमः। स्वागतम्। अद्य अतीव सरलः उपक्रमः। अत्र पश्यामः अस्माकं रचनात्मकं कार्यं खण्ड ब, तत्र चित्रं दृष्ट्वा पञ्चवाक्यानि लिखत् इति गतिविधिः अस्ति। तदेव अत्र एकं चित्रमस्ति, भवन्तः सर्वे पश्यन्तु। अत्र केचन शब्दाः पर्वतः, हरितमा, पशवः, क्रीडाङ्गणः, गोपालकः, वृक्षाः, अन्ये शब्दाः शब्दानामपि उपयोजनं भवन्तः कर्तुं शक्नुयात्। एतत् चित्रं दृष्ट्वा पञ्चवाक्यानि लिखित्वा अस्माकं लेखनपुस्तिकायां स्थापयतु इति अस्य गतिविधिः। पुनः मिलामः।